द्वादश न तन्नो भवान् वै चतुर्दश भगवद्भवानो चतुर्दश तृप्पेरसवित्कथायां महत्तमैकान्तपरायणस्य नान्तं गुणानाम् अगुणस्य जग्मुः योगेश्वराये भवपाद्ममुख्याः ततो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वन् एतदुच्यते ततो भवान् वै भगवत्प्रधानो ऋषयः ऊचुः इति वर्तते। अतः ऋषयः वदन्ति यतः नः अस्माकं नालं बुद्धिः अस्माकं श्रीमद्भागवतकथायाः श्रवणे अलं बुद्धिः कदापि न भविष्यति। कियत्कालपर्यन्तं भवता एतदुच्यते ऋषिभिः उच्यते सूतं प्रति कियत्कालपर्यन्तं भवद्भिः भगवत्कथा उच्यते कथ्यतां वयं श्रोतुम् उत्सुकाः सन्ति वयं श्रोतुम् उत्सुकाः स्मः वयम् अतः अस्माकम् अलं बुद्धिः नास्ति इति अतः हे विद्वन् इति उच्यते। हे विद्वन् सर्वं जानाति भवान् भागवतादिपुराणं सम्यक् जानाति अतः भवान् विद्वान् वर्तते। संबोधना विभक्तौ हे विद्वन् इति रूपं हे विद्वन् भगवत्प्रधानः अर्थात् भगवान् एव अस्मिन् प्रधानो वर्तते। भगवत्प्रधानः सर्वव्यापारेषु उद्देश्यः यस्य सः भगवत्प्रधानः अर्थात् सर्वव्यापारेषु भगवन्तम् उद्दिश्य एव अस्माकं सर्वे व्यापाराः भवन्ति। अतः भगवत्प्रधानः भवान् सर्वदा भागवतादिकथामेव कथयन् सर्वत्र लोके अटति हे सूतपुराणिक। अतः भवान् भगवत्प्रधानो वर्तते। भगवान् एव भवद्विषये प्रधानः वर्तते। सर्वव्यापारेषु उद्देश्यः यस्य सः भगवत्प्रधानः भगवान् वितनोतु विस्तारयतु। अतः नः शुश्रूषतां नः अस्माकं भगवत्कथायाः श्रोतुम् अत्यन्तम् इच्छा वर्तते। वयं शुश्रूषवः श्रोतुमिच्छवः वयम् अतः शुश्रूतां नः विशुद्धं हरेरुदारं चरितं वितनोतु। विशुद्धम् अत्यन्तं जगति शुद्धं वर्तते किम् एकमेव अत्यन्तं शुद्धं दोष अपेतं शुद्धं वस्तु किं वर्तते जगति भगवान् एव भगवच्चरितमेव। अतः भगवच्चरितं हरेः उदारं भगवच्चरितम् अत्यन्तं लोके विशुद्धं वर्तते। अतः शुश्रूषतां नः हरेरुदारं भगवच्चरितं विशुद्धं भगवच्चरितं हे विद्वन् अस्माकं प्रति नः वितनोतु कृपया अस्माकं प्रति हरिकथां वदतु भागवतकथां भवानेव वदतु। महत्तमैकान्तपरायणस्य तदेव अतः तदपि पुनः एकवारम् अत्रैव उच्यते। ततो भवान् मयि भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेः इति उक्तम्। हरेः उदारं चरितं भवान् अस्माकं प्रति कथयतु इति अत्र उक्तम्। हरिः कीदृशः वर्तते इति चेत् अतः तदुच्यते महत्तमैकान्तपरायणस्य महत्तमश्च एकान्तश्च परायणश्च महत्तमैकान्तपरायणः अर्थात् महतां ब्रह्मादीनाम् अतिशयेन श्रेष्ठः अतः महत्तम एकान्तपरायणः कः भगवान् एव महत्तमैकान्तपरायणस्य इति वर्तते।
अन्ते प्रलये एक एव वर्तते द्वितीयः न भवति अतः सः एकान्तः कः एकान्तः कः विष्णुः हरिः एकान्तः इति कुतः विष्णोः नामधेयम् इति चेत् अन्ते एक एव वर्तते अतः एकान्तः प्रलयकाले एकः एव भगवान् हरिः वर्तते अन्यत् किमपि नास्ति अतः सः एकान्तः इति उच्यते तदेव चतुश्लोकी भागवतम् इति वर्तते किल तत्र एतदेव उक्तम् चतुश्लोकी भागवतं ज्ञातं किल तत्र आरम्भे एतदेव उक्तम् नान्यद्यत्र सत्परं पश्चादहं त्वमेकश्च यो वशिष्येत सोऽस्म्यहम् इति अहमेव मासमग्रे च नान्यद्यत् सत्परं पश्चादहं त्वमेतश्च यो वशिष्येत सोऽस्म्यहम् इति उक्तम् यतो महान्ति भूतानि इति तत्रापि एतदेव उच्यते अतः सः एकान्तः अन्ते प्रलयकाले एक एव द्वितीयः न भवति सः एकान्तः एवञ्च महतां ब्रह्मादीनाम् अतिशयेन श्रेष्ठः अतः महत्तमः कः भगवान् महत्तमः कः भगवान् एकान्तः कः भगवान् एकान्तः कुतः अन्ते प्रलयकाले भगवान् एक एव अवतिष्ठते इति दृष्ट्या एकान्तः भगवान् अन्ते एकः यस्य यः सः एकान्तः अनन्तरं महत्तमः महतां ब्रह्मादीनां श्रेष्ठः तमः श्रेष्ठः वर्तते अतः सः महत्तमः वर्तते एवञ्च महत्तम एकान्त अनन्तरं परायणः इति वर्तते पराः के मुक्ताः पराः के मुक्तानाम् अयनम् आश्रयः कः भगवान् एव अतः सः परायणः इति उच्यते एवञ्च महत्तमश्च एकान्तश्च परायणश्च महत्तमैकान्तपरायणः इति रूपम् कः हरिः तस्य महत्तमैकान्तपरायणस्य भगवतः हरेः उदारं विशुद्धं चरितं शुश्रूतां नः विद्वन् वितनोतु सम्यक् विस्तारयतु विस्तररूपेण अस्माकं प्रति कथयतु तत्र संकोचो मास्तु इति इदानीं मुनयः वदन्ति ततो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वान् ततो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वन् वितनोतु कः वितनोतु भवान् वितनोतु कीदृशः भवान् वितनोतु किं वितनोतु किं वितनोतु भवान् चरितं वितनोतु कीदृशः भवान् भगवत्प्रधानः भवान् एवञ्च भगवत्प्रधानः भवान् चरितं वितनोतु इति उक्तम् भगवत्प्रधानः भवान् कीदृशं चरितम् उदारं चरितं कस्य उदारं चरितं हरेरुदारं चरितं कथमभूतस्य हरेः महत्तमानन्दपरायणस्य हरेः उदारं विशुद्धं चरितं वितनोतु केषां प्रति वितनोतु भवान् केषां प्रति वितनोतु इति चेत् नः वितनोतु कथं भूतां नः शुश्रूषताम् एवञ्च भगवत्प्रधानः भवान्
महत्तमैकान्तपरायणस्य हरेः उदारं विशुद्धं चरितं पुनः कीदृशं विशुद्धं चरितं शुश्रूषतां नः वितनोतु कदा वितनोतु ततः ततो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वान् शुश्रूषतां नो वितनोतु विद्वान् यतः अस्माकम् अलं बुद्धिः नास्ति। हरिकथायाः श्रवणे आचार्य कृपया एतावत्पर्यन्तम् अस्तु, पुनः अस्माकम् अन्यत् कार्यं वर्तते, अतः मास्तु इति कदापि एते शौनकाः कदापि न उक्तवन्तः। अतः अस्माकम् अलं बुद्धिरेव नास्ति इति वदन्ति। भगवतां भगवत्प्रदानः इत्यस्य अर्थः कः? भगवतां सौभाग्यवतां पुंसां प्रदानः भवान् तदेव उच्यते। भगवत्प्रदानः इत्यस्य अर्थद्वयं, भगवानेव प्रदानः अर्थात् सर्वव्यापारेषु मध्ये भगवानेव प्रदानो वर्तते, अतः यस्य सः भगवत्प्रदानः। अन्यत् पुनः किं? भगवत्प्रदानः इत्यस्य भगवताम् अर्थात् लोके ये सौभाग्यशालिनः वर्तन्ते तेषां मध्ये तेषां पुंसां प्रधानः, तेषां प्रदानः कः? भवानेव। अतः भवान् भगवत्प्रधानो वर्तते इति षष्ठीसमासमपि कर्तुं शक्यते। वितनोतु विस्तारयतु भगवानेव प्रदानः यस्य इति मते तथापि भवति। भगवानेव प्रदानः यस्य सः भगवत्प्रदानः। महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वान् विद्वांसौ विद्वांसः हे विद्वन् इति संबोधना विभक्तौ, संबोधनायां प्रथमा विभक्तौ विद्वन् इति रूपम्। वि तनुविस्तारे इति धातुः, अतः वितनोतु वितनुतात् तनोतु तनुतात् तनुतां तन्वन्तु इति लोट् लकारे प्रार्थनायां लोट् इति अस्माभिः ज्ञातव्यम् इति उक्तम्। अनन्तरं तन्नः परं पुण्यमतं वृतार्थम् आख्यानमत्यद्भुतयोगनिष्ठम् आख्याह्यनन्तचरितोपपन्नम् परीक्षितं भागवरामिरामम्। आचार्य अस्माकम् अन्यः श्लोकः अस्ति। हरे नमः। तन्नः परं पुण्यमतं वृतार्थम् आख्यानमत्यद्भुतयोगनिष्ठम् आख्याहि तत्र आख्याह्यनन्त चरितोपपन्नम् पारीक्षितं भागवताभिरामम् इति वक्तव्यम्। अत्रापि कश्चन अस्माकम् अग्रिमः श्लोकः इदानीं कः श्लोकः वर्तते? स वै महाभागवत परीक्षित् तद्वर्तते वा? आमामाम् एवं तत्र व्यत्यासः किञ्चित् व्यत्यासः वर्तते। अत्र प्रथमतः एतदेव वर्तते। तन्नः परं पुण्यमतं वृतार्थम् आख्यानमत्यद्भुतयोगनिष्ठम्। अनन्तरं हरेः चरितानाम् अनन्तत्वात् तेषां मध्ये सूतः वदति, तेषां मध्ये किं वक्ष्यामि? भगवतः यच्चरितं वर्तते तच्चरितम् एकम् इति न, अनन्तं चरितं वर्तते।
हरेः उदारचरितानाम् अनन्तत्वात् तेषां मध्ये अहं किं वक्ष्यामि भोः इति प्रश्नं मा कुरुत इति शौनकाः वदन्ति। हे इति प्रश्नः मास्तु। अभिलषितचरितम् इदानीं तव यद् अभिलषितं वर्तते भगवतः चरितं तद्वदतु, तदपि वयं श्रोतुम् उत्सुकाः स्मः। अतः तव यस्मिन् चरिते भवतः प्रीतिरस्ति तमेव चरितं, तदेव चरितमस्माकं प्रति वदतु, वयं श्रोतुम् इदानीं सन्नद्धाः इति उच्यते। तन्नः परं पुण्यम् असंवृतार्थम् आख्यानम् अत्यद्भुतयोगनिष्ठम्। तत् आख्यानम् अस्माकम् आख्याहि इत्यत्र अन्वयः। तदाख्यानम् अस्माकं प्रति आख्याहि, आख्यानम् आख्याहि, आख्यानम् अस्माकं प्रति वदतु भवान् इत्यर्थः, वितनोतु इत्यर्थः। कीदृशं तदाख्यानम् इत्यस्य परम् अत्यन्तं जगति उत्कृष्टं वर्तते। अनन्तरं पुनः कीदृशं पुण्यम् अर्थात् पुरातनं वर्तते, पुण्यजनकं वर्तते, पवित्रं वर्तते, पुनानं वर्तते। अनन्तरं पुनः कीदृशं वर्तते असंवृतार्थम्, असंवृतः न संवृतः। संवृतत्वं नाम अस्पष्टत्वम्, असंवृतत्वं नाम न अस्पष्टत्वं स्पष्टत्वम्। एवञ्च असंवृतः अर्थः, स्पष्टः अर्थः पुरुषार्थः यस्मात् भवति तत् असंवृतार्थम्। अर्थात् यस्य चरितस्य श्रवणेन अस्माकं मोक्षः अवश्यं भवत्येव तादृशं भगवच्चरितम् अहम् इदानीं वयं श्रोतुम् उत्सुकाः इत्यर्थः। अतः पुण्यं वर्तते असंवृतार्थम्, संवृतार्थं न, तत् असंवृतार्थम् अर्थात् पुरुषार्थः स्पष्टरूपेण यस्मात् भवति तत् असंवृतार्थम्। अनन्तरम् अत्यद्भुतयोगनिष्ठम्, अत्यद्भुतानां योगानाम्, अत्यद्भुतयं योगानाम् अर्थात् भक्तिज्ञानादि लक्षणानाम् अत्यद्भुतानां योगानां निष्ठा स्थितिः वर्तते। प्रतिपाद्यतया नितरां स्थितिः यस्मिन् वर्तते तत् अत्यद्भुतयोगनिष्ठम्। अर्थात् अस्य अर्थः कः? अत्यद्भुतानां योगानां, भक्तियोगः, कर्मयोगः, ज्ञानयोगः इति उच्यते किल। एतेषां समेषाम् अत्यद्भुतयोगानां निष्ठा स्थितिः यस्मिन् तत् अत्यद्भुतयोगनिष्ठम्। यस्मिन् चरिते कर्मयोगः वर्तते, भक्तियोगः वर्तते, ज्ञानयोगः वर्तते। अतः सर्वे योगाः यस्मिन् चरिते वर्तन्ते तादृशं चरितम् अत्यद्भुतयोगनिष्ठं चरितम्, असंवृतार्थं चरितं, पुण्यं चरितं, परं चरितम्। अनन्तरं तादृशं चरितम् अस्माकं प्रति आख्याहि इति उच्यते। अनन्तरं कालतः देशश्च अनन्तस्य अपरिच्छन्नस्य हरेः चरितेन उपपन्नम्। कीदृशी कथा वर्तते तस्मिन् चरिते इति चेत् देशतः कालतः यः अनन्तस्य गुणतः अनन्तस्य अपरिच्छन्नस्य हरेः भगवतः चरितेन उपपन्नं सहितं वर्तते। अतः चरितोपपन्नम् आख्यानम्, चरितोपपन्नम् आख्यानम्। किं तच्चरितोपपन्नं? चरितेन उपपन्नं सहितम् इत्यर्थः। कीदृशं तच्चरितं नाम
ದೇಶತಃ ಕಾಲತಃ ಗುಣತಃ ಅನಂತಸ್ಯ ಭಗವತಃ ಹರೇಃ ಚರಿತೇನ ಉಪಪನ್ನಂ ಸಹಿತಂ ಯುಕ್ತಂ ಸಮ್ಮಿಲಿತಂ ಅನಂತರಂ ಪುನಃ ಕೀದೃಶಂ ತಚ್ಚರಿತಂ ಆಖ್ಯಾನಂ ಪಾರೀಕ್ಷಿತಂ ಪರೀಕ್ಷಿತ್ ಸಂಬಂಧಿ ವರ್ತತೆ ಅರ್ಥಾತ್ ಪರೀಕ್ಷಿತ್ ರಾಜ एतत् सर्वं पृष्टवान् अस्ति अतः पारीक्षितं परीक्षित संबद्धि एवं परीक्षित कथापि वर्तते अत्र अतः भागवतानाम् अभिरामम् अनन्तरं भागवताभिरामम् ये भागवताः इति ये वर्तन्ते अत्यन्तं भगवन्निष्ठाः भगवद्भक्ताः ये वर्तन्ते तेषाम् अभिरामः भागवताः अभिरमन्ते अस्मिन् इति भागवताभिरामम् भागवताः अस्मिन्नेव चरिते अभिरमन्ते पुनः पुनः क्रीडन्ति पुनः पुनः सुखमनुभवन्ति तादृशम् आख्यानम् अस्माकं प्रति आख्याहि इति उच्यते भागवतानाम् अभिरामम् भागवतानां मनोहरं तथापि विग्रहवाक्यं कर्तुं शक्यते एवञ्च भागवतानाम् अभिरामं मनोहरम् अथवा भागवताः अभिरमन्ते अस्मिन्निति भागवताभिरामम् एवञ्च भागवताभिरामं पारीक्षितं चरितोपपन्नम् आख्यानम् आख्याहि इति उक्तम् आख्याहि आख्याहि त्वम् आख्याहि इत्यर्थः अतः आख्याहि चरितम् आख्यकम् किम् आख्याहि चरितम् आख्याहि कीदृशं चरितम् आख्यानं परं पुनः कीदृशं पुण्यं पुनः कीदृशम् असंवृतार्थं पुनः कीदृशम् अत्यद्भुतयोगनिष्ठं पुनः कीदृशं चरितोपपन्नं पुनः कीदृशं पारीक्षितं पुनः कीदृशं भागवताभिरामम् आख्याहि इति तत्र अन्वयः एवञ्च तत् नः तस्मात् कारणात् नः अस्माकं प्रति हे सूतपुराणिका अस्माकं प्रति परं पुण्यम् असंवृतार्थम् अत्यद्भुतयोगनिष्ठं चरितोपपन्नं पारीक्षितं भागवताभिरामम् आख्याहि अनंत चरितोपपन्नम् इत्यर्थः न केवलं चरितोपपन्नम् अनंत चरितोपपन्नम् इति वर्तते देशतः कालतः यस्य अन्तः नास्ति अपरिच्छिन्नस्य अनन्तस्य चरितेन उपपन्नं युक्तम् अनन्तचरितोपपन्नम् त्रुटिः कदाचित् भवेत् तत्र अनन्ताचरितोपपन्नम् इति वर्तते अस्माकं पुस्तके तत् न समीचीनं भवति अनन्तचरितोपपन्नम् इति भवेत् तत्र अतः शुद्धीकरणम् आवश्यकं तत्र अन्नापरां पुण्यमसंवृतार्थम् आख्यानमत्यद्भुतयोगनिष्ठम् आख्याह्यनन्तचरितोपपन्नम् पारीक्षितं भागवताभिरामम् हरे नमः श्रीकृष्णार्पणमस्तु हरे नमः भवतां पुस्तके किं वर्तते